विश्वामित्र वच श्रुत्वा कथां ते रघुनन्दनः उवाच परमप्रीतो मुनिं दीप्तमिवानलम् श्रोतुमिच्छामि भद्रन्ते विस्तरेण कथामिमाम् पूर्वको मे कथं ब्रह्मन् यज्ञं वै समुपाहरत् विश्वामित्रस्तु काकुत्स्थम् उवाच प्रहसन्निव श्रूयतां विस्तरो रामा सगरस्य महात्मनः शङ्करश्वशुरो नाम्ना हिमवानचलोत्तमः विन्ध्यपर्वतमासाद्य निरीक्षेते परस्परम् तयोर्मध्ये प्रवृत्तोऽभूत् यज्ञः स पुरुषोत्तमा स हि देशो नरव्याघ्र प्रशस्तो यज्ञकर्मणि तस्याश्वचर्यां काकुत्स्था दृढधन्वा महारथः अंशुमानकरोत्तात सगरस्य मते स्थितः तस्य पर्वणि तं यज्ञम् यजमानस्य वासवः राक्षसीं तनुमास्थाय यज्ञियाश्वमपाहरत् ह्रियमाणे तु काकुत्स्था तस्मिन्नश्वे महात्मनः उपाध्याय गणाः सर्वे यजमानमथाब्रुवन् अयं पर्वणि वेगेन यज्ञियाश्वोपनीयते हर्तारं जहि काकुत्स्था हयश्चैवोपनीयताम् यज्ञच्छिद्रं भवत्येतत् सर्वेषामशिवायनः तत्तथा क्रियतां राजन्
यथा छिद्रः क्रतुर्भवेत्। उपाध्याय वचः श्रुत्वा तस्मिन् सदसि पार्थिवः षष्टिं पुत्रसहस्राणि वाक्यमेतदुवाचः। गतिं पुत्रान पश्यामि रक्षसां पुरुषर्षभाः मन्त्रपूतैर्महाभागैः आस्थितो हि महाक्रतुः। तद्गच्छत विचिन्वध्वम् पुत्रका भद्रमस्तु वः समुद्रमालिनीं सर्वां पृथिवीमनुगच्छता एकैकयोजनं पुत्रा विस्तारमधिगच्छता। यावत्तुरगसन्दर्शः तावत्खनतमेदिनीम् तं चैव हयहर्तारम् मार्गमाणाममाज्ञया। दीक्षितः पौत्रसहितः सोपाध्यायगणो ह्यहम् इह स्थास्यामि भद्रं वो यावत्तुरगदर्शनम्। इत्युक्ता हृष्टमनसो राजपुत्रा महाबलाः जग्मुर्महीतलं रामा पितुर्वचनयन्त्रिताः। योजनायाम विस्तारम् एकैको धरणीतलम् विभिदुः पुरुषव्याघ्रा वज्रस्पर्शसमैर्नखैः। शूलैरशनिकल्पैश्च हलैश्चापि सुदारुणैः भिद्यमाना वसुमती ननादरघुनन्दन। नागानां मथ्यमानानां असुराणां च राघवा राक्षसानां च दुर्धर्षः सत्त्वानां निनदो भवत्। योजनानां सहस्राणि
षष्टिं तु रघुनन्दना बिभिदुर्धरणीं वीराः रसातलमनुत्तमम् एवं पर्वतसंबाधम् जम्बूद्वीपं नृपात्मजाः खनन्तो नरशार्दूला सर्वतः परिचक्रमुः ततो देवाः स गन्धर्वाः सासुराः सह पन्नगाः सम्भ्रान्तमनसः सर्वे पितामहमुपागमन् ते प्रसाद्य महात्मानम् विषण्णवदनास्तदा ऊचुः परमसन्त्रस्ताः पितामहमिदं वचः भगवन् पृथिवी सर्वा खन्यते सगरात्मजैः बहवश्च महात्मानो हन्यन्ते तलवासिनः अयं यज्ञहरोऽस्माकम् अनेनाश्वोपनीयते इति ते सर्वभूतानि निघ्नन्ति सगरात्मजाः इत्यार्षे श्रीमद् रामायणे वाल्मीकीय आदिकाव्ये बालकाण्डे एकोनचत्वारिंशत् सर्गः।